ॐ अथ भूसूक्तम् ॐ भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्याया दधे आयङ्गौः पृष्णिरक्रमीत सदन्मातरं पुनः पितरं च प्रयन्त्सुवः त्रिगुंषद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना व्यख्यन्महिषः सुवः यत्त्वा आक्रुद्धः परो वपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समारभन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितृणागुश्रोत्रयुञ्चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सीद समुद्रवती सावित्री हनो देवी मह्यङ्गी महीधरणी महोव्यथिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषिणी इन्द्रपत्नी व्यापिनी सुरसरिदिह पायुमती जलशयिनी श्रियन्धाराजा सत्यन्धो परिमेदिनी श्वोपरिधत्तं परिगाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् महीं देवीं विष्णुपत्नीमजूर्यां प्रदेची मेनागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रौणैतिश्रव इच्छमाना पुण्यज्ञश्लोकं यजमानाय कृण्वती ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ।